प्रातःकालिकसत्रे वयं किञ्चित् परिचयरूपेण माघस्य विषये, काव्यस्य शैली कीदृशी भवति तद्विषये श्रुत्वा, मङ्गलाचरणम् इत्युक्ते किं तस्य प्रकारान् दृष्ट्वा, प्रस्तुत महाकाव्ये कीदृशं मङ्गलं महाकविना आचरितम् इति श्रुतवन्तः। प्रायः पद्यत्रयम् अस्माभिः अवलोकितम्। क्या तत्र कथा किं प्रचलति? नारदः नाम आम् कृष्णं प्रति आगच्छन् वर्तते। तत्र प्रथमं तु किम् अस्ति इति भानमेव नासीत्। तदनन्तरं तथापि तत्र विभाविताकृतिः कश्चन अस्ति, शरीरी अस्ति इति ज्ञातवान्। तदनन्तरं अयं तु नारदः इति अबोधि सः। एतावत्पर्यन्तं वयं श्रुतवन्तः। वंशस्थ छन्दसः लक्षणमपि पठितवन्तः। अस्तु, कथा तु दृष्ट्वा ज्ञायते, परन्तु छन्दसः लक्षणं यदि स्मरामः चेत् यत्र कुत्रचिदपि दृष्ट्वा अयं श्लोकः कस्मिन् छन्दसि इति ज्ञातुं शक्नुमः। अस्तु, तदेतत् वाक्यम् अस्ति, सर्वेषां पार्श्वे पुस्तकं पश्यामि। अस्तु, तद् वंशस्थ छन्दसः वाक्यम् अस्ति खलु, जतौ तु वंशस्थ मुदीरितं जरौ इति। भवतां पुस्तके अस्ति न वा तत्? नो चेत् लेखितुमपि शक्नुमः। जतौ तु न्यूनं श्रूयते। जतौ तु वंशस्थ मुदीरितं जरौ। जतौ तु वंशस्थ मुदीरितं जरौ। अस्तु, अहम् अत्र लेखिष्यामि, चिन्ता नास्ति। न श्रूयते सम्यक् चेत् अहम् अत्र लेखिष्यामि पश्चात्। अस्तु, तर्हि वंशस्थलक्षणस्य इदम् उदाहरणम् अस्ति। तर्हि अस्माभिः प्रथमपद्ये अस्य लक्षणस्य किं कृतवन्तः? घटनां कृतवन्तः। द्वितीयपद्ये तृतीयपद्ये भवद्भिः तथैव करणीयम् अस्ति न वा, सङ्घटते न वा इति अभ्यासः करणीयः। अस्तु, तदनन्तरम् अधुना चतुर्थः श्लोकः अस्ति। कीदृशम् अमुं नारदः इति अबोधि। श्रीहरिः कीदृशं नारदः इति अबोधि, अस्य चिन्तनं प्रचलति। नारदस्य वर्णनम् अस्ति अत्र। कीदृशः नारदः इति चेत् नवानधोधो वृहतः पयोधरान् समूढकर्पूरपरागपाण्डुरं क्षणं क्षणोत्क्षिप्तगजेन्द्रकृत्तिना स्फुटोपमं भूतिसितेन शम्भुना। स्फुटोपमम् अमुं नारदः इति अबोधि। पूर्वतनवाक्येन सह अन्वयः। स्फुटोपमं, केन स्फुटोपमं? शम्भुना। शम्भुना स्फुटोपमं। कीदृशेन शम्भुना? भूतिसितेन शम्भुना स्फुटोपमम् अमुं नारदः इति अबोधि। अस्तु, पुनः कीदृशं? क्षणोत्क्षिप्त गजेन्द्रकृत्तिना। अस्य किं तात्पर्यमस्ति? क्षणोत्क्षिप्त गजेन्द्रकृत्तिः। गजेन्द्रकृत्तिः इत्युक्ते चर्म। गजेन्द्रचर्म केन धृतम् अस्ति? शम्भुना धृतम् अस्ति। कश्चन गजासुरः आसीत्, तस्य चर्मणः स्पर्शः अधः भवति चेत् पुनः सः जीवनं प्राप्नोति इति कथा। अतः सः उपरि धृतवान् महादेवः। क्षणोत्क्षिप्त गजेन्द्रकृत्तिना,
कदा इति चेत् यदा नृत्योत्सवः तस्य अस्ति, भगवान् नटराजः अस्ति खलु, अभिनयवशात् उत्क्षिप्ता ऊर्ध्वीकृता गजेन्द्रकृत्तिः येन एवं भवति। क्षणम् इत्युक्ते क्षणमात्रं, क्षणम् इति अर्थ समयवाची अस्ति अधुना। अपरः यः क्षणशब्दः तस्य अर्थः उत्सवः इति। अस्तु, क्षणोत्क्षिप्त गजेन्द्रकृत्तिना, क्षणे उत्सवे उत्क्षिप्त गजेन्द्रकृत्तिना, उत्क्षिप्ता गजेन्द्रकृत्तिः अनेन इति। क्षणोत्क्षिप्त गजेन्द्रकृत्तिः शम्भुः, तस्य तृतीयान्तं रूपम् अस्ति। स्वल्पकालम् एव तथा ऊर्ध्वीकृता अस्ति गजेन्द्रकृत्तिः अनेन, तादृशेन शम्भुना, भूतिसितेन शम्भुना स्फुटोपमं। पुनः कीदृशम् इति चेत् अधोधः नवान् बृहतः पयोधरान्, नवान् बृहतः पयोधरान्। अस्य किं तात्पर्यं? नवान् पयोधरः मेघः, नूतन मेघः इति तात्पर्यं। किं तात्पर्यं? नूतन मेघः नाम इदानीम् एव समुद्रात् जलम् आनीतवान् मेघः, तस्य उपमा अत्र दीयते। तादृशान् मेघान् इति तात्पर्यम्। अस्तु, समूढ कर्पूर पराग पाण्डुरं, समूढ कर्पूर पराग पाण्डुरं। समूढ शब्दस्य कः अर्थः? परिपक्वं, परिपक्वम् इति अर्थः। कर्पूरं भवति खलु, आरार्तिक्यं कुर्मः, तस्य परागः चूर्णिः, तस्य वर्णः कीदृशः भवति? पाण्डुरवर्णः, श्वेतवर्णः, तदिव पाण्डुरम्। अस्तु, अत्र समूढ कर्पूर पराग पाण्डुरम् इत्यत्र कथं समासः? समूढश्च असौ, समूढञ्च असौ कर्पूरं, समूढ कर्पूरम् इति। समूढ कर्पूरस्य परागः समूढ कर्पूर परागः, समूढ कर्पूर परागः इव पाण्डुरः, समूढ कर्पूर पराग पाण्डुरः, घनः इव श्यामः, यथा समासः अस्ति स एव समासः, परन्तु तत्र परागः एव कीदृशः? समूढ कर्पूर परागः अस्ति। तत्र प्रथमं समासं कृत्वा तदनन्तरं पाण्डुर शब्देन समासः। स्पष्टं वा? समूढ कर्पूर पराग पाण्डुरः, तं समूढ कर्पूर पराग पाण्डुरम्। अस्तु, तदनन्तर एकं विशेषणम् एतत् अस्ति। अपरं विशेषणम् आसीत् क्षणोत्क्षिप्त गजेन्द्रकृत्तिना भूतिसितेन शम्भुना स्फुटोपमम्। अपरं किमस्ति? नवान् बृहतश्च पयोधरान् अधः अधः वर्तमानम् इति अत्र करणीयम्। अस्तु, अत्र अधः अधः, अधः इत्युक्ते अधस्तात्, अधः इत्युक्ते अधस्तात् इति अर्थः भवति। अधः अधः इत्युक्ते सामीप्ये द्वित्वं भवति। उपरि अधस्, उपर्यधधसः सामीप्ये इति अस्ति, तस्य समीपे वर्तमानम् इति अर्थः अतः आयाति। अवगतवन्तः वा? पयोधरान् अधोधः इति कथनेन पयोधराणां सामीप्यं समीपे वर्तमानम् इति तात्पर्यम्। अस्तु, अत्र पयोधरान् अधोधः इति अस्ति, द्वितीया दृश्यते खलु, नवान् बृहतः पयोधरान्, तस्य समीपम् इति वदामः चेत् का विभक्तिः? षष्ठी भवति खलु।
तस्य अधः अत्र अत्र किमर्थं द्वितीया अत्र किमर्थं द्वितीया इति चेत् न अधोदः इत्यस्य योगे पयोधरान् इत्यत्र द्वितीया अस्ति। किमर्थं तत्र द्वितीया इति चेत् एकं वार्तिकमस्ति श्लोकवार्तिकमस्ति अभिसर्वतसोः कार्या धिगुपर्यादिषु त्रिषु द्वितीया म्रेडितान्तेषु ततोऽन्यत्रापि दृश्यते। उभ सर्व उभतः सर्वतः एतेषां योगे परितः द्वितीया विभक्ति भवति। तदनन्तरम् आम्रेडितान्तेषु उपर्यादिषु त्रिषु आम्रेडितम् इत्युक्ते यस्य बारद्वयम् उच्चारणं भवति यस्य शब्दस्य तत्र द्वितीयः यः शब्दः तस्य आम्रेडितसंज्ञा भवति तस्य परम् आम्रेडितम् इति। किं द्विः उक्तं यत् पदं तत्र द्वितीयं पदम् आम्रेडितसंज्ञां प्राप्नोति। अधः अधः इत्यत्र बारद्वयम् उच्चारणम् अस्ति द्वितीयं यत् अधः इति पदं तत् आम्रेडितम् अस्ति। तर्हि आम्रेडितान्तेषु उपर्यादिषु त्रिषु उपरि अधि अधः यत्र कुत्रापि बारद्वयम् उच्चारणम् अस्ति द्वितीयस्य तस्य परं रूपम् आम्रेडितम् इति अस्ति। अस्तु तर्हि उपरि अधः अधः एते यदि आम्रेडितान्ताः स्युः नाम एतेषां बारद्वयम् उच्चारणम् अस्ति चेत् एतेषां योगे का विभक्तिः भविष्यति द्वितीया विभक्तिः भविष्यति। अस्तु तर्हि अत्र अधः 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 पयोधरस्य अधः इति तात्पर्यं नास्ति पयोधरस्य समीपं वर्तमानम् इति तात्पर्यम् अस्ति। अतः अधः अधः सामीप्यद्वित्वं भवति अधः शब्दस्य उपरि अधः अधः इत्येषां सामीप्ये द्वित्वं भवति। अतः अस्तु तर्हि अत्र किं जातं प्रथमं तु द्वितीया विभक्तिः अस्ति अयं विषयः। तदनन्तरम् उपरि अध अधि अधस् एतेषां द्वित्वं सामीप्यार्थे भवति इत्यपि अस्ति। अतः पयोधरान् अधः वर्तमानं समीपे वर्तमानम् इति अर्थः आगच्छति वर्तमानम् इति अध्याह्रियते। तर्हि कीदृशम् अमुं नारदः इति अबोधि इत्यस्य उत्तरे एतत् पद्यम् अस्ति। अधुना भवन्तः वदन्तु कथं वदिष्यामः। कीदृशम् अमुं नारदः इति अबोधि नवान् बृहतः पयोधरान् अधः अधः वर्तमानम्। द्वितीयं समूढ कर्पूर पराग पाण्डुरम्। तदनन्तरं क्षणं क्षणोत्क्षिप्त गजेन्द्र कृत्तिना भूतिसितेन शंभुना स्फुटोपमं क्षणम् एव शंभुः इव प्रतीयमानम् इति। यतः गौरवर्णः अस्ति नारदः अतः एव पाण्डुरम् इति विशेषणं खलु। नारदस्य वर्णः गौरवर्णः अस्ति। महेश्वरः आम्। अतः भूतिसितेन भस्मोद्धूलितेन शंभुना स्फुटोपमम् इति तात्पर्यम् आगतम्। अत्र कः दोषः दूरान्वयः एतद् वस्तुतः कुलकम् अस्ति। कुलकम् अत्र सप्तश्लोकानाम् एकस्यामेव क्रियायाम् अन्वयः अस्ति अतः कुलके प्रायः न भवेत्। अस्तु आम् अत्र स्फुटोपमम् इति अस्ति। अस्तु स्फुटोपमम् इत्यत्र कथं समासः वक्तुम् इच्छन्ति वा। स्फुटोपमम्
कथम अत्र समासः भवितुम् अर्हति? शम्भुना नारदः स्फुटोपमः अस्ति खलु, तर्हि किं तात्पर्यं भवन्तः चिन्तयन्ति अत्र? स्फुटोपमः, स्फुटा उपमा यस्य, शम्भुना स्फुटा उपमा यस्य इति तात्पर्यम्। अत्र तृतीया विभक्तिः अस्ति, शम्भुना इत्यत्र या तृतीया विभक्तिः, सामान्यतः तत्र तुल्यार्थकशब्दानां योगे तृतीया भवति। तुल्यार्थैः अतुलोपमाभ्यां तृतीयान्यतरस्याम् इति सूत्रम् अस्ति। अस्तु, तुल्यार्थवाचकः शब्दः, तेन तुल्यः सदृशः, एते शब्दे सर्वेपि शब्दाः, परन्तु उपमा शब्दस्य योगे न भवति इति सूत्रे एव लिखितम्। अतुलोपमान्यतरस्यां, तुल्यार्थक शब्दानां योगे तृतीया भवति, परन्तु तुला उपमा, तस्य उपमा इति प्रयोगः खलु, तेन उपमा तस्य उपमा इति प्रयोगः भवति। तर्हि उपमा शब्दस्य योगे कथं तृतीया? अत्र उपमा शब्दः गुणीभूतः भवति, समासे अस्ति खलु, स्फुटा अन्यतरस्याम् इति विकल्पः अस्ति, अतः तृतीया, नाम तृतीयायाः प्राप्तिः एव न इति प्रश्नः। तृतीयायाः प्राप्तिरेव कथं? यतः उपमा शब्दं विहाय, तुला शब्दं विहाय एव विकल्पेन तृतीयायाः प्रसक्तिः खलु। सूत्रस्य अर्थः सः, तुल्यार्थैः योगे तृतीया विकल्पेन भवति, परन्तु तुला उपमा शब्दौ विहाय। सूत्रस्य तात्पर्यं तत्। तर्हि अत्र तु उपमा शब्दः अस्ति, उपमा शब्दस्य योगे कथं तृतीया क्रियते इति प्रश्नः। तत्र समाधानं किम् इति, यत्र साक्षात् उपमा शब्दस्य प्रयोगः, नाम येन तु उपमा अस्ति तेन सह साक्षात् योगः सम्बन्धः अस्ति चेत् तत्र तु न भवति। अत्र समस्तपदम् अस्ति, यदा समासः भवति तदा उपमा शब्दः गुणीभूतः भवति। बहुव्रीहेः तात्पर्यं किमस्ति? अन्य पदार्थ प्रधानो बहुव्रीहि। अस्तु, तर्हि स्फुटा उपमा यस्य, तस्यार्थस्य प्राधान्यं, समस्यमान शब्दौ गुणीभूतौ स्तः, अतः तृतीया भवितुम् अर्हति इति वदति। अन्यत् एकं प्रमाणम् अस्ति, स्वयं पाणिनेः तेनैकदिक् इति सूत्रम् अस्ति। किं सूत्रम् अस्ति? तेनैकदिक्। अस्तु, तेनैकदिक्, अत्र एकशब्दस्य तुल्यम् इति अर्थः। तेन एकदिक्, एकादिक् इति एकशब्दस्य अन्वयः कुत्र अस्ति? दिक् शब्देन सह अन्वयः अस्ति, तेन अन्वयः नास्ति, तथापि तत्र तृतीया कृता वर्तते। अतः यत्र गुणीभूतत्वं, यत्र अप्रधानम् अस्ति तत्रापि कर्तुं शक्नुमः इति पाणिनिः एव प्रमाणम्। अतः अत्र तृतीया अस्ति। पुनः वदामि, अस्माकं प्रश्नः अयम् आसीत्, भूतिसितेन शम्भुना स्फुटोपमं अमुं नारदः इत्यबोधि, एतत् सम्पूर्णवाक्यम् आसीत्। अस्तु, तर्हि कम् अबोधि? शम्भुना स्फुटोपमम्। प्रश्नः, शम्भुना इति तृतीया केन सूत्रेण? शम्भुना इति तृतीया केन सूत्रेण भवति? अस्तु, तत्र सामान्यतः तेन तुल्यः, तेन सदृशः इत्यादिषु स्थलेषु तृतीया भवति, सम्यगेव, परन्तु अत्र तु तथा नास्ति। अत्र तु उपमा शब्दस्य साक्षात् प्रयोगः, उपमा शब्दस्य यत्र साक्षात् प्रयोगः तत्र तृतीया न प्राप्नोति। अस्तु, सूत्रे एव अतुलोपमान्यतरस्याम् इति उक्तम्। तर्हि कथं कुर्वन्ति अत्र तृतीया विभक्तिम् इति प्रश्नः। तत्र समाधानरूपेण उच्यते,
स्फुटोपमम् इत्यत्र उपमा शब्दस्य यद्यपि प्रयोगः अस्ति परन्तु तस्य साक्षात् अन्वयः न भवति खलु, अत्र न भवति, साक्षात् अन्वयः न भवति। अतः साक्षात् अन्वयः न भवति किमर्थं कुर्वन्ति इति प्रश्नः। साक्षात् अन्वयः न भवति चेदपि कृतम् अस्ति स्वयम् आचार्येण। कुत्र कृतं? तेन एकदिक्, एकशब्दं तुल्यार्थवाचिनं मत्वा तस्य योगे तेन इति तृतीया प्रयोगः। अतः अत्रापि तथैव महाकविना तादृशः प्रयोगः कृतः। अस्तु। अथवा शम्भुना सह स्फुटोपमम् इति सरलमार्गः अपि आश्रितुं शक्यते। कीदृशम् अमुं? शम्भुना सह स्फुटोपमं। सः अत्र अध्यारित्य सह योगे तृतीयां कुर्वन्तु, एवमपि कृतमस्ति। अस्तु। तदनन्तरम् अस्माकम् अग्रिमः श्लोकः। आम्, भवन्तः पठितुम् इच्छन्ति? प्रयत्यताम् इच्छन्ति चेत्। दधान व्रतति ततीरिव। अस्तु। अमुं नारदं ददर्श। अमुं ददर्श, अमुं नारदः इति अबोधि। कीदृशम् अमुं नारदः इति अबोधि नाम अयं नारदः अस्ति इति ज्ञातुं किं किं तत्र प्रथमं चिह्नानि वदति। अयं श्वेतवर्णः अस्ति, अयम् एतादृशः अस्ति इति। शम्भुः इव श्वेतवर्णः इति उक्तम्। अधुना किं वदति? तस्य अन्यानि विशेषणानि अत्र बोधयति। अमुं किं कुर्वाणम् इत्युक्ते अत्र जटाः इति अस्ति खलु। जटाः, दधाः, जटाः दधानम् इति अस्ति। जटाः दधानं। दधानम् इति कीदृशः प्रयोगः? कीदृशं रूपम् अस्ति दधानम् इति? शानच्, धत्ते इति भवति खलु। शानजन्तं रूपं दधानं। जटाः दधानं धारयन्तम् इति। अस्तु। अधुना जटानां विशेषणम् अस्ति। किं भूताः जटाः? अम्भोरुह केसरद्युतिः। अम्भोरुह शब्दस्य कः अर्थः? अम्भसि कमलं, पद्म। अम्भोरुह इत्युक्ते पद्म। तस्य केसरः इत्युक्ते परागः, तत्र मध्यवर्ती भागस्य परागः केसरः। तस्य द्युतिः, द्युतिः इत्युक्ते दीप्तिः, दीप्तिः। अस्तु। तर्हि कीदृश्यः जटाः सन्ति? अम्भोरुह केसरद्युतिः। अम्भोरुह केसरस्य यः प्रकाशः, यः वर्णः भवति, या दीप्तिः भवति, तादृश दीप्तिमत्यः जटाः। कथम् अत्र समासं कुर्मः? अम्भोरुहस्य केसरः अथवा अम्भोरुहानां केसराः। तदनन्तरम् अम्भोरुह केसराः अथवा एकवचनेपि कर्तुं शक्नुमः। केसरस्य द्युतिः, अम्भोरुह केसरस्य द्युतिः, अम्भोरुह केसरद्युतिः। अधुना पुनः बहुव्रीहि समासः। अम्भोरुह केसरद्युतिः इव द्युतिः यासां ताः। अस्तु।
अम्भोरुह केसरद्युतिः इव द्युतिः यासां ताः अम्भोरुह केसर द्युतयः भवति। द्वितीया बहुवचने द्युतिः। अस्तु, द्वितीया बहुवचने द्युतिः। तादृशीः जटाः दधानम्। अस्तु, पुनः पुनः तस्य अपरं विशेषणं किम् अस्ति? शरच्चन्द्रमरीचिरोचिषम्। शरच्चन्द्रमरीचिरोचिषम्। शरदः चन्द्रमाः कीदृशः भवति? तस्य मरीचिः अत्यं पूर्णचन्द्रमाः भवति। तस्य किरणः, मरीचि शब्दस्य अर्थः किरणः। तद्विव रोचिः नाम प्रकाशः यस्य। शरच्चन्द्रमरीचिरोचिषः किरणः इति अर्थः। अस्तु, शरद इंदु किरण दीप्तिम् इति वदति। अस्तु, यथा वयं तत्र अम्बोरुह केसरद्युतिः इत्यत्र समासं कृतवन्तः तद्वत् अत्रापि। शरदः चन्द्रः शरच्चन्द्रः, शरच्चन्द्रस्य मरीचिः शरच्चन्द्रमरीचिः, शरच्चन्द्रमरीचेः रोचिः शरच्चन्द्रमरीचिरोचिः, शरच्चन्द्रमरीचिरोचिः इव रोचिः यस्य सः शरच्चन्द्रमरीचिरोचिः तं शरच्चन्द्रमरीचिरोचिषम्। अस्तु, एकं विशेषणम् आसीत् अम्बोरुह केसरद्युतिः जटाः दधानम्। अपरमस्ति शरच्चन्द्रमरीचिरोचिषम्। अस्तु, ऋतुः ऋतुः एव। अस्तु, तत्र यदा श्रीमद्भागवते रासस्य वर्णनम् आयति शरच्चन्द्रमा अस्ति इति कारणेन पूर्णा रात्रिः भवति इति तत्र शरदोत्फुल्लमल्लिकाः इति प्रयोगः अस्ति खलु तत्र। अंतर्भावः इति कश्चन विषय शरद ऋतु लहर्याम् अस्ति। अस्तु अस्तु, तर्हि आम् शरच्चन्द्रमरीचिरोचिषम्। पुनः जटा इति शब्दः। जटा जटे जटाः, अत्र द्वितीया बहुवचनं। स्त्रियां नकारः न भवति। अस्तु, तदनन्तरं व्रतति तुहिनस्थलीरुहः विपाकपिङ्गाः व्रतति ततीः इव, एतदपि विशेषणम् अस्ति। अस्तु, किम् अत्र विपाकपिङ्गाः तुहिनस्थलीरुहः, तुहिनम् इत्युक्ते हिम। तत्र तुहिनस्थल्यां ये रोहन्ति जायन्ते ते तुहिनस्थलीरुहः अथवा ताः, अत्र लतायाः चर्चा अस्ति। तुहिनस्थलीरुहः, हिमस्थल्यामपि लताः भवन्ति इति स्वयं कविः वदति। तुहिनस्थल्यां लताः भवन्ति, तुहिनस्थल्यां रोहन्ति इति तुहिनस्थलीरुहः। व्रतति ततीः, व्रतति इत्युक्ते लताः, तासां संघः, ततिः नाम संघः। अस्तु, तर्हि व्रतति ततीः द्वितीया बहुवचनं।
प्रतति ततीः तुहिनस्थलीर्वः विपाकपिङ्गाः इव अम्भोरुह केसरद्युतिः जटाः दधानं धराधरेन्द्रं शरच्चन्द्र मरीचिरोचिषं इव अमुं नारदः इति अबोधि इति अस्ति। अस्तु, अत्र तुहिनस्थलीरुहः, अत्र तुहिनस्थली इत्यत्र यथा देवब्राह्मणः इति पदमस्ति खलु। देवब्राह्मणः नाम देवश्च असौ ब्राह्मणश्च इति नास्ति, देवपूजकः ब्राह्मणः। देवपूजकः ब्राह्मणः अयं मध्यमपदलोपी समासः इति उच्यते। किमुच्यते? मध्यमपदलोपी समासः। तो एवमेव द्विशतं त्रिशतम् इति व्यवहारः भवति खलु। तत्र किं तात्पर्यमस्ति? द्विगुणितं शतं, द्विशतं। तत्रापि मध्यमपदलोपी कर्मधारयः। अस्तु, अत्रापि तुहिनस्थली इत्यत्र तुहिनयुक्ता स्थली, तुहिनस्थली इति मध्यमपदलोपी समासः वर्तते। अस्तु, तत्र रोहन्ति इति महिनस्थली तुहिनस्थली रुवः। प्रातः काले क्विप् प्रत्ययस्य चर्चा अस्माभिः कृता खलु। अत्रापि स एव क्विप् प्रत्ययः। यत्र प्रत्ययस्य स्वरूपं न दृश्यते अधिकतया क्विप् एव भवति। तत्र अधिकतया, सर्वत्र न, अधिकतया। रोहन्ति इति धातुः, रुह धातुः अस्ति। तुहिनस्थली रुह इति प्रातिपदिकं, प्रत्ययः न दृश्यते खलु, अतः क्विप् एव अस्ति। अत्र तुहिनस्थली रुह इति प्रातिपदिकं भवति। प्रथमा एकवचने किं भवति? किं महोदय? ढ प्रत्ययः न। तुहिनस्थली रुह इति क्विप् प्रत्ययः। रुवः इति द्वितीया बहुवचनान्तम्। किं भवति? रुट्, रुट्। ढक्, ढ प्रत्ययः, ढ न न, ढ प्रत्ययः भवति चेत् रुह इति प्रातिपदिकम् एव न जायते खलु। रुह, अत्र तु तुहिनस्थली रुह इति प्रातिपदिकं, तस्य द्वितीया बहुवचनान्तं रूपं तुहिनस्थली रुहः इति। किं? विपाकपिङ्गाः। आम्, तत्र तुहिनस्थल्यां याः लताः भवन्ति तासां परिपक्वावस्था। आम्रं हरितं भवति, यदा विपाकः जायते तर्हि कः वर्णः? पीतवर्णः भवति खलु। तद्वदेव विपाकपिङ्गाः परिणामकपिशाः इति उक्तमस्ति। पक्ववर्णाः। अस्तु, अत्र व्याख्याकारः वदति तुहिनस्थल्यां लतानां परिपक्वता अपि संभवति वा इति प्रश्नः प्रथमः। तुहिनस्थल्यां लतानां परिपक्वता भवति वा इति प्रश्नः। तदानीम् अत्र एकं प्रसङ्गं स्मारयति। विषकीटकन्यायः इति कश्चन न्यायः भवति। अस्तु, विषकीटकन्याय नाम विषोत्पन्नः कीटः यः अस्ति सः विषेण न म्रियते। मरणं तु भवति परन्तु विषेण न म्रियते। तद्वत् तुहिनस्थल्यां याः लताः सन्ति तुहिनकारणेन तेषाम् इति तात्पर्यम्। अतः पक्वता संभवति इति बोधयति। अस्तु, धराधरेन्द्रम्। अस्तु, अधुना सम्पूर्णं वाक्यं वदामः कथम् इति चेत् अमुं नारदः इति अबोधि। अमुं कीदृशम्?
इति चेत् अम्बोरुह केसरद्युतिः विपाकपिङ्गाः तुहिनस्थलीरुहः व्रतति ततीः इव जटाः दधानम् दधानं तदनन्तरं शरच्चन्द्रमरीचिरोचिषं धराधरेन्द्रम् इव। अस्तु, तर्हि अत्र हिमालयेन सह अत्र किमस्ति, औपम्यम् अस्ति। धराधरेन्द्रः इव इति अस्ति इति तात्पर्यं। धराधरेन्द्रम् इव अमुं दृष्ट्वा नारदः इति अबोधि। अस्तु, एवम् अर्थं कुर्वन्तु अथवा एतत् एवं कुर्वन्तु, यथा कश्चित् एतादृशं धराधरेन्द्रं पश्यति तथैव सः विभुः श्रियः पतिः हरिः अमुं नारदः इति अबोधि। एवमपि कर्तुं शक्नुमः। अस्तु, तदनन्तरं प्रश्नः अस्ति। अतः एव विपाकपिङ्गाः, पिङ्गवर्णः। केसरस्यापि तादृशः एव वर्णः, कपिशवर्णः। न कृष्णवर्णः न, कपिशवर्णः। अस्तु, तदनन्तरम् अपरः श्लोकः, षष्ठः श्लोकः। अस्तु, पठन्तु। वसान द्युति सुवर्णसूत्रा कलिताधराम्बराम् तनुम् अत्रापि तदेव मुनिं किं पूर्वं तु तत्र व्रतति तति इति अत्र वाससस्सकारत्रयं तत्र आम् सत्यम्। अस्तु, यमकः। अस्तु, अत्र विडम्बयन्तम् इति द्वितीयान्तम् अस्ति। फिषङ्गमौञ्जीयुजम् अर्थात् अत्रापि द्वितीया। अर्जुनच्छविम् अञ्जनद्युति एणाजिनं वसानम् अत्र द्वितीया। तदनन्तरं अपरस्यां पंक्तौ तनुम् इति द्वितीया अस्ति। तनुम् इति द्वितीया। तनुः कीदृशी? सुवर्णसूत्रा कलिताधराम्बरा तनुः अस्ति द्वितीयायां। सुवर्णसूत्रा कलिताधराम्बरां तनुम्। अस्तु, कस्य तनुः? क्षितिवाससः तनुं विडम्बयन्तम्। अस्तु, विडम्बयन्तं नाम अनुकुर्वन्तम्। हिमालयेन सह उपमा कृता उपरि। अत्र बलरामः, क्षितिवासाः कः? बलरामः। अस्तु, भगवान् बलरामः नीलवर्णः, तद् नीलवर्णस्य अम्बराणि धरति। अस्तु, अस्तु, अतः भगवान् श्रीकृष्णः पीताम्बरः, बलरामः नीलाम्बरः। क्षितिशब्दस्य अत्र नीलवर्णः इति अर्थः अस्ति। अस्तु, क्षितिः वासः यस्य सः क्षितिवासाः बलरामः, तस्य क्षितिवाससः तनुं नाम शरीरं, विडम्बयन्तम् अनुकुर्वन्तं। कीदृशीं तनुम् इति चेत् तस्य विशेषणम् अस्ति सुवर्णसूत्रा कलिताधराम्बराम्। सुवर्णसूत्रं यज्ञोपवीतसूत्रं भवति खलु।
यज्ञोपवीतसूत्रं कीदृशं? सुवर्णसूत्रम् अस्ति। अथवा यज्ञोपवीतं ब्राह्मणानां तथा भवति, कपिशवर्णस्य यज्ञोपवीतं भवति इति कुत्रचित् उल्लेखः अस्ति। अत्र न, अत्र किम् अस्ति, उत्तरीयवस्त्रं भवति खलु, तत्र मेखला धार्यते। किं धार्यते? मेखला धार्यते। तस्यां मेखलायां उत्तरीयं वस्त्रं आबद्धं भवति। अस्तु, तत् तात्पर्यमस्ति। सुवर्णसूत्राकलिताधराम्बराम्। अधराम्बरम् इत्युक्ते उत्तरीयम्। अधराम्बरं यत् अस्ति, कीदृशम् अस्ति अधराम्बरं? सुवर्णसूत्रेण आकलितम् अस्ति, बद्धम् अस्ति। केन बद्धम् अस्ति? सुवर्णसूत्रेण। मेखला भवति खलु, तत्र तदपि वर्णनम् अस्ति। अधुना अत्र वर्णनम् अधराम्बरे यत् सूत्रम् अस्ति तत् सुवर्णसूत्रम् इति बोधयितुम् अस्ति। अस्तु, सुवर्णसूत्राकलिताधराम्बराम्। सुवर्णस्य सूत्राणि, सुवर्णसूत्राणि, सुवर्णसूत्रैः आकलितं, सुवर्णसूत्राकलितम्। अस्तु, अधरं च तद् अम्बरम् अधराम्बरम्। अधरं च तत् अम्बरम् अधराम्बरम्। अधोवस्त्रम् इति तात्पर्यम्। अधराम्बरं नाम अधोवस्त्रं। कीदृशम् अस्ति? सुवर्णसूत्राकलितम् अस्ति। सुवर्णसूत्रैः आकलितम् अस्ति। तर्हि सुवर्णसूत्राकलितम् अधराम्बरं यस्यां सा सुवर्णसूत्राकलिताधराम्बरा तनुः। अवगतवन्तः? कीदृशी तनुः? सुवर्णसूत्राकलिताधराम्बरा तनुः। प्रथमायां द्वितीयायां तनुम्। तनुम्। अस्तु, विडम्बयन्तम् अनुकुर्वन्तम् इति। पुनः कीदृशं? पिशङ्गमौञ्जीयुजम्। पिशङ्गमौञ्जीयुजम्। अत्र मौञ्जी इत्युक्ते मेखला भवति। मौञ्जी इत्युक्ते किं भवति? मेखला। तत्र मुञ्जः इति तृणविशेषः अस्ति, तस्य विकारः मौञ्जी इति भवति। तृणविशेषेण निर्मिता मौञ्जी कीदृशी अस्ति? पिशङ्गवर्णा अस्ति। अस्तु, पिशङ्गमौञ्जी। पिशङ्गमौञ्ज्या युक्ता या किमस्ति? मेखला कीदृशी अस्ति? पिशङ्गवर्णा वर्तते। पिशङ्गवर्णस्य अत्र पर्यायवाचि शब्देन हरिद्रारुणा मेखला इत्युक्तम्। हरिद्रायाः यः वर्णः भवति, कीदृशः? पूर्णतया पीतः अपि न भवति, रक्तः अपि न भवति, तयोः मिलितवर्णः भवति। अरुणवर्ण। हरिद्रारुणां मेखलां धारयन्तम्। अस्तु, हरिद्रारुणां पिशङ्गमौञ्जीयुजम्। पिशङ्गमौञ्जीयुजम् इत्यस्य पिशङ्गमौञ्जीं युनक्ति इति पिशङ्गमौञ्जीयुक् इति भवति। अत्रापि क्विप् प्रत्ययः। अत्रापि कः प्रत्ययः? क्विप्। क्विप् प्रत्ययः अस्ति। युज् धातुः क्विप् प्रत्ययः आगत्य गच्छति। प्रथमा एकवचने युज् इत्यस्य युक् इति भवति। अस्तु, पिशङ्गमौञ्जीयुक्, तस्य द्विवचनं पिशङ्गमौञ्जीयुजम्। तदपरम् अर्जुनच्छविम्। अर्जुनशब्दस्य अत्र अर्थः धवलवर्णः, श्वेतवर्णः। श्वेतच्छविम् इति अर्थः। श्वेतः छविः यस्य।
मौञ्जी एवं मेखला। नारदस्य, अत्र नारदस्य बलरामेण सह उपमा क्रियमाणा अस्ति। अस्तु। आम्। तदनन्तरम् अर्जुनच्छविः, अर्जुनच्छविः नाम श्वेता, छविः यस्य सः। अस्तु। तदनन्तरम् अञ्जनद्युति एणाजिनं वसानम्। अञ्जनद्युति, अञ्जनं भवति खलु, अक्षि धार्यते। अस्तु। आम्। अञ्जनस्य द्युतिः कीदृशी भवति? कृष्णवर्णात्मिका भवति। अञ्जनस्य द्युतिः अञ्जनद्युतिः, अञ्जनद्युतिः इव द्युतिः यस्य तत् एणाजिनम् अस्ति। अञ्जनद्युति, यथा पूर्वं वयं कृतवन्तः खलु, उपमानार्थे बहुव्रीहिसमासं कृतवन्तः पूर्वमपि। केसरद्युतिः इति साधितवन्तः, तद्वय अत्रापि अस्ति। अञ्जनद्युति एणाजिनम्, एणाजिनः, एणाजिनम् इत्युक्ते मृगचर्म, कृष्णाजिनम्। अस्तु। मृगचर्म, तद् वसानं, वसानम् इत्युक्ते धारयन्तम्, आच्छादयन्तम्। तत्र वस आच्छादने धातुः अस्ति। वस्ते, वसाते, वसते इति आत्मनेपदरूपाणि भवन्ति। अस्तु। वसा, अतः एव वसानम् इति शानच् प्रयोगः अत्र। सत्यं। कृष्णाजिनम् एवं मृगच, कृष्णमृगः एव तत्र। सत्यं, बहवः सन्ति। किञ्चित् आम्। अञ्जनेन सह तुलना अस्ति। अञ्जनद्युतिः एनाजिनम् अस्ति चेत् तस्य वर्णः स्पष्टः, यथा अञ्जनस्य वर्णः कथं भवति तथा। अस्तु। अञ्जनद्युति एणाजिनं वसानं पिशङ्गमौञ्जीयुजम् अर्जुनच्छविं सुवर्णसूत्राकलिताधराम्बरां क्षितिवाससः तनुं विडम्बयन्तम्, विडम्बयन्तम् इव, विडम्बयन्तम् अमुं नारदः इति अबोधि। अस्तु। अत्र इव शब्दस्य तत्र साक्षात् प्रयोगः अस्ति वा अत्र श्लोके? इव शब्दस्य सदृशवाचकशब्दानां प्रयोगः नास्ति, परन्तु विडम्बयन्तम् इति कथनेन उपमा इति भाति, अतः आर्थी उपमा इति उच्यते। अत्र उपमा अस्ति परन्तु आर्थी उपमा वर्तते, शब्दतः नास्ति, अर्थमाध्यमेन वर्तते। अतः व्याख्याकारः वदति पूर्वम् अपि नारदस्य वर्णः कीदृशः इति चेत् उक्तम् आसीत् खलु, कथम् अस्ति? शरच्चन्द्रमरीचिरोचिः अस्ति इति। ततः पूर्वमपि समूढकर्पूरपरागपाण्डुरः सः इति उक्तं। बारं बारं सः शुभ्रवर्णः शुभ्रवर्णः इति कथनस्य अधुनापि अर्जुनच्छविः इति वदति, आवश्यकता का इति प्रश्नः। तत्र वदति व्याकरणं तु नास्ति खलु, एतत् सूत्रं नास्ति यत्र लाघवगौरवचर्चा आदृता भवेत्, एतत् अत्र अनुवृत्तेः विषयः नास्ति, काव्यं तु विनोदाय, अतः अत्र चिन्ता नास्ति इति समाधत्ते। अस्तु। ततः परम् एतावत्पर्यन्तं स्पष्टमस्ति? अस्तु।
तत्र एक कोशस्य वाक्यम् अत्र दत्तमस्ति वलक्षो धवलोऽर्जुनः। वलक्ष शब्दस्यापि तत्र धवलार्थे प्रयोगः भवति। कृष्णमीगचर्म इत्येव तात्पर्यम्। आम् सत्यम्, एणाजिनं नाम कृष्णमीगचर्म इति कृतमस्ति। अस्तु, ततः परं विहङ्गराजाङ्गरुहैरिवायतैर्हिरण्मयोर्वीरुहवल्लितन्तुभिः कृतोपवीतं हिमशुभ्रमुच्चकैर्घनं घनान्ते तडितां गुणैरिव। उभयविधपाठः अस्ति, पाठभेदः अस्ति। गणैरिव अपि अस्ति, गुणशब्दस्यापि समूह एव अर्थः अपि भवति। अतः धन्यवादः। अस्तु, अधुना कृतोपवीतम् इति द्वितीयान्तम् अस्ति। कृतोपवीतम्, अन्यत् किम् अस्ति द्वितीयान्तम्? तडितां गुणैः इव घनं। तडितां गुणैः घनम् इति तदपि द्वितीयान्तम् अस्ति। एतादृशम् अमुं नारदः इति अबोधि। अस्तु, अत्र कथं कृतोपवीतं? कृतम् उपवीतम् अनेन सह कृतोपवीतः तं कृतोपवीतम्। अस्तु, तस्य उपवीतं कीदृशम् अस्ति इति चेत् हिरण्मयोर्वीरुहवल्लितन्तुभिः। हिरण्यस्य विकारः हिरण्मयम्। अस्तु, तत्र हिरण्मय शब्दस्य अर्थः हिरण्यस्य विकारः, सुवर्णम् इति तात्पर्यम्। ऊर्वीरुह, ऊर्वीरुह इत्युक्ते ऊर्वी नाम पृथिवी, ऊर्व्यां रोहन्ति इति ऊर्वीरुहः। वृक्ष अत्र वल्ली इति लता स्वीकृतमस्ति। अस्तु, तस्य तन्तुभिः सूत्रैः, लतावृक्षसूत्रैः। कीदृश लतावृक्षस्य सूत्राणि कीदृशानि? हिरण्मयानि। कीदृशानि? हिरण्मयानि, सुवर्णस्य यथा वर्णः तादृशानि। तैः कृतोपवीतं, पुनः किं भूतं? हिमशुभ्रं, हिमः इव शुभ्रः, हिमशुभ्रः तं हिमशुभ्रं। पुनः तत्र ऊर्वीरुहवल्लितन्तुभिः इत्यस्य विशेषणम् अन्यत् तृतीयान्तपदमस्ति। किम् अस्ति वदन्तु? उच्चकैः, उच्चकैः इति तृतीयान्तमस्ति वा? उच्चैः इति तु अव्ययम्। आम्, तत्र किमस्ति? स्वार्थे कन् प्रत्ययः भवति। उच्चैः इत्येव अर्थः उच्चकैः इत्यस्य भवति। आम्, उच्चैः नाम उच्चकैः नाम उच्चैः एव। तृतीयान्तं पदम् अन्यत् किमस्ति? तडितां गणैः इव। अस्तु, अत्र तृतीयान्तम् अस्ति। अन्यत् किमस्ति? इव आयतैः। आम्, विहङ्गराजाङ्गरुहैः इव आयतैः। विहङ्गः कः? विहङ्ग शब्दस्य अर्थः विहायसा गच्छन्ति इति विहङ्गाः। विहायसो विहच इति वार्तिकम्। तत्र विहायसा आकाशमार्गेण गच्छन्ति इति अर्थे विहायस् इति पूर्वक गम धातोः तत्र ड प्रत्ययः भवति। विहङ्गमः अपि भवति, विहगः अपि भवति। अस्तु, विहङ्गः अपि भवति। अत्र विहङ्गः पक्षी भवति। विहङ्गानां राजा गरुडः। विहङ्गराजः कः? गरुडः। अस्तु, गरुडस्य अङ्गरुहाः, अङ्गेषु रोहन्ति लोमाः,
अथवा पक्षः पक्षः अस्तु तर्हि अत्र विहङ्गराजाङ्गरुहैः इव आयतैः गरुडपक्षैः एव कृतमस्ति गरुडस्य पक्षाः तत्र आयतः नाम दीर्घः विस्तृतः तावत् विस्तृतः इति तात्पर्यम् अस्तु तर्हि विहङ्गराजाङ्गरुहैः इव आयतैः विस्तृतैः अथवा दीर्घैः विहङ्गराजस्य अङ्गरुहः अपि सौवर्णाः भवन्ति हिरण्मयाः भवन्ति तथा अस्ति विहङ्गराजगरुडस्य कथं भवन्ति पक्षाः सौवर्णाः भवन्ति अतः विहङ्गराजाङ्गरुहैः इव आयतैः कीदृशः ते तडितां गुणैः घनान्ते तत्र मेघानां विद्युतः भवन्ति घनान्ते वर्षानन्तरं तेषां स्वरूपं कीदृशं भवति यदा सजलः मेघः तस्य वर्णः कृष्णवर्णः यः आगमनसमये मार्गे अहम् एतदेव चिन्तयन्ती आसम् यथा मार्गेन वर्णं नाम एकस्मिन् भागे घनः अस्ति कृष्णवर्णः अपरस्मिन् भागे शुभ्रवर्णः घनः अस्ति विलक्षणं चिन्तनम् अस्तु तर्हि घनान्ते वृष्ट्यनन्तरं मेघस्य वर्णः कीदृशः शुभ्रवर्णः भवति अस्तु घनान्ते वर्षाक्षये घनमिव अभ्रम् इव निर्जलमेघम् इव शुभ्रवर्णं नारदस्य कृते अस्ति हिमशुभ्रम् उक्तं खलु हिमशुभ्रम् अमुं पुनः तडितां गुणै घनान्ते तडितां गुणैः इव घनम् उभयथा पाठः अस्ति तत्र गण द्वयोः अपि शब्दयोः समूहः इत्येव अर्थः अस्ति अस्तु एतादृशं पुनः उच्चकैः उन्नतमपि अस्ति घनान्ते शरन्मुखे तत्र च निर्जलानपि मेघानां विद्युतः भवन्त्येव अतः तादृशं शुभ्रवर्णम् इति तात्पर्यम् अधुना अन्वयं कुर्मः अस्तु विहङ्गराजाङ्गरुहैः इव आयतैः हिरण्मयोर्विरुहवल्लितन्तुभिः कृतोपवीतं घनान्ते तडितां गुणैः इव घनम् उच्चकैः हिमशुभ्रम् अमुं नारदः इति अबोधि अस्तु एवम् अन्वयः वर्तते आम् एतत् कुलकम् एव अस्ति तत्र नारदस्य विषये एव वर्णनम् अत्र चलति तत्र क्षितिवासाः इति पदम् आसीत् खलु क्षितिवासाः बलरामः नारदस्य विषये नारदस्य मेखला यथा अस्ति पौञ्जी पिशङ्गमौञ्जी इति उक्तं तत्र बलरामस्य यत् अधराम्बरम् अस्ति तत् कीदृशम् अस्ति सुवर्णसूत्राकलितम् अस्ति तर्हि मेखला अपि कटिप्रदेशे धार्यते खलु तर्हि यथा सुवर्णसूत्राकलिताधराम्बरं वरः तत्र बलरामः भवति तस्य तनुम् कुर्वन् इव नारदः इति एवमस्ति अतः साक्षात् नोक्तवान् बलरामः इव इति नोक्तवान् तनुं विडम्बयन्तम् अमुम् इति उक्तवान् आम्
अत्र घनशब्दस्य वृष्टिः इति अर्थः। जल न मेघस्य अन्ते न नाम वृष्टि यदा समाप्ता तदनन्तरम् इति अन्तः नाशः। तदानीं सौधामिन्यः भवन्ति वा? तत्र सौदामिन्यः भवन्ति कदा भवन्ति? वृष्ट्याः समाप्ते वा? पूर्वमेव भवन्ति पश्चादपि भवन्ति एव इति व्याख्याकारेण तथा व्याख्यातमस्ति। अत्र तत्र निर्जलानामपि मेघानां सौदामिन्यः भवन्ति एव इति वदति। न सत्यं। तत्र हिंदी भाषा जहाँ न पहुँचे रवि वहाँ पहुँचे कवि इति वाक्यमस्ति। सत्यं। शरत्कालस्य इति अत्र उद्बोधयति। घनान्ते इत्युक्ते शरदि। घनान्ते वर्षाक्षये घनम् इव अभ्रम इव निर्जलमेघम् इव इति। घनान्ते नाम शरदि। घनान्तः इत्युक्ते शरत्कालः वा? घन मम भाषा तत्र सन्देहविशौषधिः सन्देहविशौषधिः तद् भिन्नम् अस्ति वा? तथा वा? सन्देहविशौषधिः आम् अस्तु। एतत् अस्य PDF उपलभ्यते महोदय अस्ति। घनान्ते नाम शरद ऋतौ इति तत्र तु संशयः नास्ति, परन्तु वृष्टिः समाप्यते तदनन्तरं कथं सौदामिनी इति संशयः। गीते अपि आगच्छति गहनारण्ये घनान्धकारः, परन्तु तत्र गहन तत्र घनान्धकारः अस्तु। तर्हि अधुना अग्रे सरामः वा? विश्रामकालः कः? विश्रामकालः अस्ति वा? विश्राम अस्तु। अवकाशः जलपानार्थं गन्तुं शक्नुवन्ति तर्हि।